राधे कृष्ण। ओम श्री गुरुभ्यो नमः। श्रीमन्नारायणीयं दशकं नंबर 71 केशिवधः व्योमासुरवधश्च। ट्यून् मोक्षार्थ। यत्नेषु सर्वेष्वपि नावकेशी केशी स भोजेशितुरिष्टबन्धुः त्वं सिन्धुजावाप्ययितीव मत्वा सम्प्राप्तवान् सिन्धुजवाजिरूपः गन्धर्वतामेष गतोऽपि रूक्षैः नादैः समुद्वेजितः सर्वलोकः भवद्विलोकावधि गोपवाटीं प्रमर्द्य पापः पुनरापदत्वां दाक्ष्यार्पिताङ्ग्रेस्तव दाक्ष्य एषः चिक्षेप वक्षो भुवि नामपादं भृगोः पदाघातकथां निशम्य स्वेनापि शक्यं तदितीव मोहात् प्रवञ्चयन्नस्य कुराञ्चलं द्राक् अमुं च चिक्षेपित दूरदूरं सम्मूर्छितोऽपि ह्यतिमूर्छितेन क्रोधोष्मणाकादितुमातृतस्त्वां त्वं वाहदण्डे कृततिश्च वाहां दण्डं यदास्तस्य मुखे तदानीं तद्वृद्धिरुद्धश्वसनो गतासुः सप्ती भवन्नप्ययमैक्यमागात् आलम्बमात्रेण पशोऽसुराणां प्रसादके नूत्न इवाश्वमेधे कृते त्वया हर्षवशात् सुरेन्द्राः त्वां तुष्टुवुः केशवनामधेयम् कंसाय ते शौरिसुतस्त्वमुक्त्वा तं तत्त्वदोत्कं प्रतिरुध्य वाचा प्राप्तेन केशिक्षपणावसाने श्रीनारदेन त्वमभिष्टुतो भूः कथापि गोपैः सह काननान्ते निलायनक्रीडनलोलुपं त्वां मयात्मजः प्राप दुरन्तमायो व्योमाभितोद्व्योमचरोपरोधी सचोरपालायितवल्लवेषु चोरायितो गोपशिशून् पशूंश्च गुहासु कृत्वा विदते शिलाभिः त्वया च बुद्ध्वा परिमर्तितोऽभूत् एवं विधैश्चाद्भुतगेलिभेदैः आनन्दमूर्छामतुलां व्रजस्य पदे पदे नूदनयन्न सीमां परात्मरूपिन् पवनेशपायाः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। राधे कृष्ण।